भरतस्य राज्ञो वंशे देवसन्निभदेहा अनेके क्षितिपतयः अजायन्त। तेषु प्रतीपाख्यः राजा सुतार्थं वने तपस्तेपे। तपसः फलरूपेण सः ओजोवन्तं पुत्रमेकम् असूत। तपसः समये स राजा अतिशान्तचित्तः शान्तप्रवृत्तिश्चासीदिति कृत्वा शान्तत्ववतो राज्ञः पुत्रत्वेन जातस्य तस्य सुतस्य शान्तनुः इति नामाभूत्। तच्छान्तनुः यौवने एव पित्रा हस्तिनापुरस्य सिंहासने अभिषिक्तः। यः पिता तदनन्तरं पट्टाभिषेकानन्तरं वनमगात्। सः स्वौजसा दैहिकेन बलेन च अन्यान् नैकान् राज्ञः विजित्य शीघ्रमेव सः शान्तः आसीत्। महतः प्रदेशस्य अधिपतिश्चाभूत्। प्रायशः सः मृगया विहारी वने गङ्गायास्तीरे चचार। तादृशी चरति शान्तनौ सति एकदा अत्यधिकं सुन्दरीं नारीं सुन्दरीषु प्रथमामिव भासमानामेकां नारीं पेशलाङ्गिनीं पीनपयोधराम् अतिलावण्य शौचाङ्गवतीं काञ्चन नारीं दृष्ट्वा क्षणे सः मोहितः आसीत् तस्याः रूपसौन्दर्येण। सापि तम् उपसृत्य तस्य कामभावं विज्ञाय तस्य निकटमागम्य यथेष्टं मां भुङ्क्ष्व राजन्, अहं त्वत् पत्नी भविष्यामि। परन्तु यदा अहं वारितः अथवा मह्यं यदि विप्रियं चोक्तं त्वया तदानीम् अहं त्वां विजहामि इति एकं समयं, नाम समयः इति पदमत्र प्रयुज्यते महाभारते। समयपदस्यार्थस्तु अत्र निबन्धः इत्यर्थः। इत्येवं तं राजानम् आकृत्य वचसा च निबध्य यथा कामं भज मां त्वम् इति सादिशद् राजानं। सोऽपि भूपतिस्तां परिणीय सुखमाप। ततः यदा तयोः पुत्राः प्रसूताः तदानीं सा
जातं जातं प्रत्येकमपि पुत्रं सा नद्याम् अपतत्। सप्तपुत्रान् सप्तात्मजां राज्ञः तस्याः सप्तात्मजान् सा जग्राह सा तत्याज तान् सा नद्याम् अपातयत्। त्यागकालं सप्तपुत्राणां सप्तसु पुत्रेषु त्यक्तेषु सः राजा निबद्धवाक् प्रगृहीतचित्तश्च अवर्तत। परन्तु अष्टमं पुत्रं च जिघांसिन्यां तस्यां सः श्लथित धृतिः सः निर्गलित धृतिः पुत्रजग्धि पुत्रघ्नि सुतघ्नि अस्मात् पापकर्मणः व्यरम अमुमपि पुत्रं मा जहि इति प्रार्थयत्। तदानीं सा प्रत्यवोचत् यत् पुत्रवतां वर अमुं पुत्रं नाहं हनिष्यामि, यतो हि अयं कालः यो मया यापितस्त्वया सः इदानीं जीर्णीभूतः, तस्य तत् कालावसानसूचकमेव त्वद् धृतिविश्लथिः। अमुं पुत्रं पोषय, योऽयं भाविनि काले महाव्रती भविष्यति इत्येवमुक्त्वा सा अन्तरधात्। ततः सः शान्तनुः तं धीरं पुत्रं लालयन् यौवने एव तं पुत्रं न सः तं लालयन् अजीवत् शान्तनुः। एकदा पुनः नद्याः तीरे चरति राजनी एका दासीया नारी, दाशो नाम धीवरः। धीवरीया पुत्री काचन मनोहरी नारी तत्र दृष्टा, राज्ञावलोकिता तत्र नदीतीरे। तदानीं सद्य आकृष्टमनाः स राजा तस्याः पितरम् उपगम्य त्वदीयां पुत्रीमिमामहं परिणेतुं वाञ्छामि। सः पिता धीवरपतिः प्रत्युवाच यत् त्वादृशः पतिः अस्माकं कुले जातायाः अस्याः न क्वचित् लप्स्यते। त्वं तु
भवान् महान् क्षत्रियः विजितानेक सामन्त राजोऽयं भवान् मत्पुत्रीम् अभिलषति इति महान् भाग्योऽस्माकं। किन्तु अस्याः दाने भवते एको निर्बन्धो वर्तते इति सोऽपि एकं निर्बन्धम् अदात्। अस्यामेव जातः पुत्रो त्वया अभिषिक्तव्यः राज्ये, न सः पुत्रः यः पूर्वमेव त्वया प्रसूतः पूर्वमेव गङ्गायां प्राप्तो वा अन्यः कश्चन पुत्रो वा यो वर्तते तेन नालङ्करणीयो सिंहासनं नालङ्करणीयं। परन्तु अस्याम् एव य उत्पन्नः सः एव भवेद् राजा इति। तम् अङ्गीकर्तुम् अक्षमः स राजा शान्तनुः तद्वरं दातुम् अनिच्छुकः सः किमपि अनुक्त्वा राज्यं प्रत्यगात्। पुत्रे अपि सत्यव्रते इदं तथ्यामिमां वार्तां संविभक्तुम् अशक्नुवानः सः शोकाब्धिनिमग्नः दैनन्दिनेषु कार्येषु अप्रवृत्तः तां नारीमेव विचिन्तयन् ववर्ते। परन्तु सत्यव्रतश्चतुरः इङ्गितज्ञः सूक्ष्मदैहिकलक्षणज्ञः पितुः शोकहेतुं विदित्वा साक्षात् धीवरपतेः भस्त्यं प्रविश्य दाश त्वत्पुत्रीं मत्पित्रे देहि, अहम् इदानीं प्रतिज्ञां कुर्वे त्वत्समीपे त्वत्पुरतः अहं नैव राजा भविष्यामि। एतत् कालात् आरभ्य मम ब्रह्मचर्यं स्यात्। अहं तु जीवनकालं मरणावधिपर्यन्तं यावदहं ब्रह्मचारी एव वर्तिष्ये इति प्रतिज्ञां कृत्वा मुदितेन धीवरनेत्रा दत्तपुत्रीकः सह तां पित्रे दातुं पितृहर्म्यं प्रति आनेतुं सज्जः आसीत्। तदानीं नभसि मेघान् विच्छिद्य मेघपथिषु देवाः सरिषिगणास्तत्र आविर्भूय अयं हि भीष्मोऽस्ति इत्येवं गभीरवचोभिः तम् अनुगृहीत्वा तस्मै आशीषः अददुः।